बोलिए उमापति महादेव की जय। काशी विश्वेश्वर महादेव की जय। नमः पार्वती पतये हर हर महादेव हर। वन्दे देव उमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनम् वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। ॐ भूर्भुवः स्वः श्रीशां सदाशिवाशुतोष महारुद्रमरनाथ हरिहर महादेव पशुपतिनाथ मृत्युञ्जय नीलकण्ठेश्वर महारुद्राय नमो नमः। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जराव्याधिर्पीडितं कर्मबन्धनैः। ॐ भूः ओं भुवः ओं स्वः ओं मह ओं जन ओं तपः ओं सत्यम्। ओं आपो ज्योतिर्रसमृतं ब्रह्मा भूर्भुवः स्वरो।